अथ पंचमोऽध्याय विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषि मा सरस्वती देवता अनुष्टुप छंद भीमा शक्ति भ्रामरी बीजमं सूर्यस्तत्वं सामवेद स्वरूपं महासरस्वती प्रतते। उत्तरचरित्र जपे पाठे विनियोगः। ध्यानम् ओम घंटा शूल हलानि शंखमुशले चक्रं धनं सायकं हस्ताब्जैर्दधितं धनन्तविलसच्चितां सुतुल्यप्रभां गौरी देहा समुद्भवां त्रिजगतां मादारभूतां महां पूर्वमन्त्रं सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाचः। पुरा शुम्भनिशुम्भाभ्यम् असुराभ्यं शचीपते त्रैलोक्यं यज्ञभागस्य हरत मदबलाशयत् तावेव सूर्यतं तदधिकारं तथोन्दवं कौबेरमथयाम्यं च चक्रे तु वरुणस्य च तावेव पवनर्धिं च चक्रतु वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्य पराजिता हरताधिकारास्त्रिदशस्ताभ्यं सर्वे निराकृता महाशुराभ्यं तं देवी संस्मरन्ते पराजितं तयास्माकं वरो देयस्तथा पत्सु स्मृताखिला भवतां नाशयिष्यामि तत्क्षणाद् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नागेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतश्रुभु। देव्युवाचः नमो दिव्यै महादिव्यै शिवाय सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मता रौद्राय नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चन्द्ररूपिण्यै शुखाय सततं नमः कल्याणे प्रणतं वृद्धै सिद्धै कुर्मे नमो नमः नैऋत्यै भूभृत्यै लक्ष्म्यै सर्वाण्यैते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यातयै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरुद्रायै नमस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृते नमो नमः या देवी सर्वभूतेषु विष्णुमायातिशब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्या विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निन्द्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तदिव्यै नमो नमः। चितिरूपेण या कृतस्नमेतद् व्याप्य संस्थिता जगद् नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टैः संसर्यत्ता सुरेन्द्रेण दिने सुसेविता करोतु शानः शुभहेतुरीश्वरी शुभानि भद्राण्य वियन्तु चापदः। या सम्प्रतं चोद्धता दैत्यता पीतैरश्माभिरीशा च सुरैर्नमस्ते। य च स्मर्ता तत्क्षणमेव हन्ति नः सर्वपादभक्तिविनम्रमूर्तिभिः। ऋषिरुवाचः एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्थाणुमभ्याययितोयै जहानव्या नृपनन्दन। शबरवित्तान् सुरान् शुभ्रोर्भवद्भिः स्तूयते त्रगा शरीरकोशधस्तस्यः समुद्भूता ब्रवीञ्चित्वा तोत्रं ममैतत् क्रियते शुम्भदैत्य निराकृतैः देवैः समेतैः समिरे निशुम्भे पराजितैः शरीरकोशधस्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णभूत्सापि पार्वती कालिकेति समख्याता हिमाचलकृताश्रया तत्त्वम्बिकं परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डश्च भृते शुम्भनिशुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा। काप्यस्ते स्त्रीमहाराजा भाषयन्ति हिमाचलं नैव तादृ क्वचिद्रूपं दृष्ट केनचिदोत्तमं। ज्ञायतां काप्यशौ देवी गुह्यतां चासुरेश्वर स्त्रीरत्नमतिचार्वाङ्गी द्योतयन्ती दिशस्तिशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादिनी वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्तिते गृह। ऐरावतसमानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चास्यं तथैवोच्चैः श्रवाहय। विमान हंससंयुक्तमेतत्तिष्ठति त्यङ्गण रत्नभूतं महानीतं यदा सिद्धो दशोद्भूतं। निधिरेष महापद्म समानीतो धनेश्वरात् किंजिकिलनं ददौ चाब्धिर्मालामल्लान् पंकजं छत्रं ते वरुणं गेहे काञ्चनस्त्रावितिष्ठति। तथायं स्कन्दवरयो योपराशित प्रजापति मर्त्योरुतक्रान्तिदा नाम शक्तिरीशा रीश त्वया हर्ता पापशलीलराजस्य भ्रातुस्तव परिगृह। निशुम्भस्याब्धिजातस्य समस्ता रत्नजायता वह्निरपि ददौ तुभ्यमग्ने शौचे च वाससि। एवं दैत्येन्द्र रत्नानि समस्तान्या हर्तानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गुह्यते। ऋषिरुवाचः निशम्येति बचु शुम्भ शतदा चण्डमुण्डयो प्रेखयामाश सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्त्यत्वा सा गात्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। सतत्र गत्वा यत्रास्ते शैलदेशोऽतिशोभने सा देवी तं ततः प्राह क्षणं मधुरया गिरा। दूतोवाचः देवी दैत्येश्वरे शुम्भस्त्रैलोक्ये परमेश्वर दूतोऽहं प्रथितस्तेन त्वत्सखाशमिहागत अव्यहताज्ञ सर्वासु यशदा देवयोनिषु निर्जिताखिलदैत्यारि सयदाः शृणुष्वतद्। मम त्रैलोक्यमखिलं मम देवा वशानुगा यज्ञभागा नहं सर्वानुपश्नामि पृथक् पृथक्। त्रैलोक्यवररत्नानि मम वश्यान्यशेषत तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरै उच्चैः श्रवा ससंज्ञं तत्प्रणिपत्यं समर्पितम्। यानि चान्यानि देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वं देवीं लोकी मन्ये वयं सा त्वमस्मानुपागच्छ यतो रत्नो भुजो वयं। ममानुजं वापि निशुम्भ मरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूता शिवयतः। परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् यतद् वृद्ध्वा समालोच्य मत्परिग्रहतां व्रज।
ऋषिरुवाचः इत्युक्त्वा सा तदा देवी गम्भीरान्ता स्मृता जगौ दुर्गा भगवती रुद्रा ययेदं धार्यते जगद्देव्योवाचः सत्यमुक्तं त्वया नात्र मिथ्या किंचित् त्वयोदितं त्रैलोक्याधिपति शम्भो निशुम्भश्चापि तादृशः किं तोत्र यत्प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञा वा कृता पुरा यो मम जयति संग्रामे यो मे दर्भं व्यापोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चरणेनात्र प्राणिनं गृह्णन्तु मे लघु दूतो उवाचः अवलिप्ता सीमयि बङ्क्त्वं देवी ब्रूहि समाग्रतः त्रैलोक्ये पुमं तिष्ठेदग्रे शुम्भनिशुम्भयो अन्येषामपि दैत्यानां सर्वदेवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवा स्थूरेषां न संयुगे शुम्भादिनीं कथा तेषां स्त्रीप्रयासस्य सुमुखं सा त्वं गच्छ मयैवोक्ता पार्श्वशुम्भ निशुम्भयो केशकर्षणनिर्धूतः गौरवामा गमिष्यसि देव्युवाचः एवमेतद् बलिशुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सा त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृत तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु यत् इति श्रीमार्कण्डेयपुराणे शावणिके मन्वन्तरे देवीमाहात्म्यो दूतदेव्या दूतसंवादो नाम 5मोऽध्यायः।